प्रजाभ्यो भयं पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो तीर्थेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। श्रीगुरुचरणकमलेभ्यो नमः। विश्वेशं माधवं कुट्लिं दण्डपाणिं च भैरव वन्दे सिन्धुहां गङ्गां भवानी मणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुर्ब्रह्मविष्णुर्महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये धर्मकामार्थसिद्धये सिद्धिबुद्धिसहिताय स्वस्ति। श्रीमन्महागणाधिपतये नमः। सङ्कल्पः। हस्ते जलाक्षतपुष्पाणिं गृहीत्वा सङ्कल्पं स्मरेयुः। ॐ तिथि विष्णुस्तथा वारं नक्षत्रं विष्णुरेव च योगस्याकरणं चैव सर्वं विष्णुमयं जगत्। ॐ विष्णुरविष्णुरविष्णुः। श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञाः प्रवर्तमानस्य अद्य श्रीब्राह्मणोणीये द्वितीयपरार्धे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते कलेशान्तर्गते अविमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते भागीरथ्याः उत्तरवाहिन्याः पश्चिमे दिग्भागे प्रभवादिषष्टि संवत्सराणां मध्ये नलनामाब्दसंवत्सरे श्रीसूर्ये सौम्यायणे सौम्यकूलः ग्रीष्मऋतौ मासानां मासोत्तमे मासे महामाङ्गल्यप्रदमासे शुभे आषाढमासे कृष्णे पक्षे कृष्णपक्षीया अद्य नवम्यां महापर्वणपुण्यतिथौ अद्य चन्द्रवासराणविदायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभचन्द्रे शुभसूर्ये शेषे सुग्रहेषु यथा यथा राशिस्थानस्थितेषु तत्सु एवं ग्रह गुणगण विशेषण विशिष्टायां वेलायां शुभपुण्यतिथौ गोत्रनामः स्वस्वगोत्रनामधेयः तुलिराम मम आत्मनः श्रुति स्मृति पुराणोक्त वेदोक्त शास्त्रोक्त पुण्यफल प्राप्त्यर्थम कायिक वाचिक मानसिक संसारिक सांसार्गिक ज्ञात अज्ञात सर्व दोष पाप शमनार्थम शरीरे आरोग्यता प्राप्त्यर्थम मनसे ईप्सित सकल कामनयाः फलसिद्ध्यर्थम श्रीगङ्गादेवी सुप्रसन्नार्थं च बहुभिः ब्राह्मणैः सह मातेश्वरी गङ्गादेवी पूजनम् अहं करिष्ये। तत्रादौ निर्विघ्नता समसिद्ध्यर्थम आदौ गणेशयन्त्रिकयोः स्मरणं च करिष्ये। ॐ मागणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। प्रसो मम आहमदानि फलमात्वमदाशिर्फलं वा अम्बे अम्बिके कालिके नमालयदिगस्सण श्वासस्य स्वतः सुभद्रिकाम् अम्बेलवासिनीं वा ध्यायि। ध्यानं समर्पयामि। श्रीगणेशाम्बिकाभ्यां नमः। ध्यानार्थे पुष्पाणि समर्पयामि। मातेश्वरि गङ्गा देवी पूजनं तथा ध्यानम। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै। ध्यानास्पदां ध्याय ध्यानं समर्पयामि। माहेश्वरि गङ्गादिभ्यै नमः। एतानि पाद्यमर्घ्यं उदयात्मनीयं सर्वाङ्गे स्नानीयं जलं समर्पयामि। यथ स्नानम। ॐ।